कुञ्जिकास्तोत्रम्। ॐ अस्य श्री कुञ्जिकास्तोत्रमन्त्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः श्री त्रिगुणात्मिका देवता ॐ ऐं बीजं ॐ श्रीं शक्तिः ॐ क्लीं कीलकं सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेन चाण्डी जापः शुभो भवेत्। कवच नार्गलास्तोत्रं कीलकं च रहस्यकं न सूक्तं नापि वा ध्यानं न न्यासो न च वार्चनं कुञ्जिकामात्रपाठेन दुर्गापाठफलं भवेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयो निरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्ध्येत् कुञ्जिकास्तोत्रमुत्तमम्। ॐ श्रूं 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 शं फट् ऐं ह्रीं क्लीं ज्वल उज्ज्वल प्रज्वल ह्रीं ह्रीं क्लीं श्रावय श्रावय शापं नाशय नाशय श्रीं श्रीं जूं सः श्रावय आदय स्वाहा। ॐ श्लीं ॐ क्लीं गां जूं सः ज्वलोज्ज्वल मन्त्रं प्रवद हं सं लं क्षं हुं फट् स्वाहा। नमस्ते रुद्ररूपायै नमस्ते मधुमर्दिनी नमस्ते कैटभनाशिन्यै नमस्ते मर्षि महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुभासुरसूदिनी नमस्ते जाग्रते देवी जपे सिद्धं कुरुष्व मे। ऐङ्कारी सृष्टिरूपिण्यै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कालरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डरूपा च ऐङ्कारी वरदायिनी विच्छे त्वं भयदां नित्यं नमस्ते मन्त्ररूपिणी। दीं दीं दूं दूर्जटेः पत्नीं वां वीं वागीश्वरी तथा क्रां क्रीं क्रूं कुञ्जिका देवी शां श्रीं श्रूं मे शुभं कुरु। हूं हूं हूङ्काररूपायै जां जीं जूं बालनादिनी ब्रीं ब्रीं ब्रां ब्रीं ब्रूं भैरवी भद्रे भवान्यै ते नमो नमः। ॐ अं कं चं टं तं पं यं सां विदुरां विदुरां विर्मदयः विर्मदय ह्रीं क्षां क्षीं जीवय जीवय त्रोटय त्रोटय जम्बय जम्बय दीपय दीपय मोचय मोचय हं फट् जों जां वौषट् ऐं ह्रीं क्लीं राज्य राज्य सञ्जय सञ्जय गुञ्जय गुञ्जय बन्धय बन्धय ब्रां ब्रीं ब्रूं भैरवी भद्रे सकुञ्च सञ्चल त्रोटया त्रोटया क्लीं स्वाहा। पां पीं पूं पार्वती पूर्णकां खीं कूं केचरी तथा म्लां म्लीं लूं मूलविस्तीर्णा कुञ्जिकास्तोत्र एतमे। अभक्ताय न दातव्यं गोपितं रक्ष पार्वती विहीना कुञ्जिका देव्या यस्तु सप्तशतीं पठेत् न तस्य जायते सिद्धिर्हरण्ये रुदितं यथा इति यामलतन्त्रे ईश्वरपार्वती संवादे कुञ्जिकास्तोत्रम्।